ओम मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र समासाश्रयविधिप्रकरणे वयं भवामः। अस्य प्रकरणस्य तत्र षष्ठः पाठः प्रवृत्तः गतपाठः। तस्मिन् षष्ठे पाठे अस्माभिः क्रमशः एते विषयाः पठिताः। ऋचः शे इति एकं सूत्रं पठितं। गायत्रीं पच्छस्संशति, गायत्रीं पच्छस्शंसति इति उदाहरणं तस्य दृष्टं। ततः सूत्रं पठितं वाघोषमिश्रशब्देषु। अत्र विकल्पेन पदादेशः पठितः। तत्र पद्घोषः, पादघोषः, पन्मिश्रः, पादमिश्रः, पच्छब्दः, पादशब्दः इति इमानि उदाहरणानि दृष्टानि। ततः वार्तिकं पठितं। निष्के चेति वक्तव्यम् इति। पन्निष्कः, पादनिष्कः इति उदाहरणं तस्य पठितं। तदनन्तरं सूत्रं पठितम् उदकस्योदसंज्ञायाम् इति। नाम उदकशब्दस्य उद इति आदेशः भवति संज्ञायां गम्यमानायां। तत्र उदमेघः इति उदाहरणं दृष्टं। तत्र वार्तिकमपि पठितम् उत्तरपदस्य चेति वक्तव्यम् इति। तेन क्षीरोदः इति उदाहरणमपि साधितं। ततः परं सूत्रं पठितम् अस्माभिः पेषं वासवाहनधिषु च इति। एतस्य सूत्रस्य क्रमशः उदाहरणानि दृष्टानि। उदपेषं विनष्टि, उदवासः, उदवाहनः, उदधिर्घटः इति इमानि उदाहरणानि दृष्टानि। एतावत्पर्यन्तं वयं गतपाठे पठितवन्तः। इदानीम् इतः अग्रिमं सूत्रम् अस्माभिः अस्ति पठनीयम्। अग्रिमं सूत्रं तत्र भवति एकहलादौ पूरयितव्येऽन्यतरस्याम् इति। सूत्रं तद् षष्ठाध्यायस्य तृतीयपादस्य ऊनषष्टितमं सूत्रमिदं भवति। तत्र पदच्छेदः एवं रीत्या अस्माभिः ज्ञातव्यः। एकहलादौ इति सप्तमे विभक्तेः एकवचनं भवति। तत्र अग्रिमं पदं भवति पूरयितव्ये इत्यपि सप्तमे विभक्तेः एकवचनम् एव भवति। ततः अग्रे अन्यतरस्याम् इति पदं भवति। सप्तमी विभक्तिप्रतिरूपकम् अव्ययं तत्। अस्तु, तत्र एकहलादौ इत्यत्र विग्रहः ज्ञातव्यः। एकश्चासौ हल् च, एकहल् इति कर्मधारयः। एकहल् आदिः यस्य सः एकहलादिः। तस्मिन् एकहलादौ इति। नाम आदौ कस्यचित् आदौ एकः एव हल् अपेक्षितः। कस्यचित् शब्दस्वरूपस्य आदौ हल् द्वयं नापेक्षितम्, अर्थात् संयोगः नापेक्षितः।
संयोगे सत्येव अनेकहल्लाभः स्यात्। अनेकस्य हलः लाभः संयोगे सति स्यात्, परन्तु सा अवस्था नापेक्षिता। अत्र आदिः नाम आदौ एकः एव हल् अपेक्षितः, तद् उदाहरणे स्फुटीभविष्यति। अन्यत्तु अत्र सरलमेव, सर्वमपि तत्र अव्यस्तं पदं वर्तते। न अस्मिन्नपि क्लेशः नास्ति, परन्तु विग्रहस्तु द्रष्टव्यः। समीचीनम्। उदकस्योदस्संज्ञायाम् इत्यस्मात् सूत्रात् उदकस्योदः इति अनुवर्तते। उत्तरपदे इति अधिकारस्तु वर्तते एव। एवं किल? किं कथयति व्याख्याता इति एकवारं पश्यामः। सूत्रार्थः ग्रन्थकारेण न कृतः, अस्माभिः द्रष्टव्यः। हल्त्वस्य एकैकवर्णधर्मत्वादेव सिद्धे एकहल्ग्रहणात् असंयुक्तत्वं लभ्यते एव। हल् इति उच्चार्यते सति एकः हल् एव खलु गृह्यते, एवं किल? नाम हल्तुं यद् वर्तते तद् एकैकवर्णधर्मत्वं भजते किल? नाम कस्यचित् एकस्य व्यञ्जनस्य कृते हल् इति कथयामः, न वा? अतः तेनैव सिद्धिः जायते। नाम एकस्य हलः लाभः तेनैव भवति इति कृत्वा एकग्रहणं किमर्थम् इति चेत् कथयति एकहल् ग्रहणात् असंयुक्तत्वं लभ्यते। नाम असंयुक्तत्वम् अत्र भवेत् कस्यचित् शब्दस्य आदौ। नाम उत्तरपदं यत् परतः अपेक्षितम् अत्र, तस्य आदौ, तस्य आरम्भे एकः एव हल् अपेक्षितः, संयोगः नापेक्षितः आरम्भे, पदस्य आदौ इत्यर्थः। इतोपि स्पष्टता उदाहरणे भविष्यति। अग्रे कथयति पूरयितव्यं पूर्णार्हं कुम्भादि, किल? पूरयितव्यम् अर्थात् पूर्णार्हं, पूरयितुं शक्यते यत्, तद् कुम्भादि। नाम यस्मिन् किमपि पूरयितुं शक्यते, जलं वा धान्यं वा अथवा यत्किमपि, यः कोऽपि द्रव्यपदार्थो वा द्रवपदार्थो वा। एवं खलु? सूत्रार्थः तर्हि अवलोक्यताम्। असंयुक्तहलादौ पूरयितव्यवाचके उत्तरपदे परे। नाम उत्तरपदं कीदृशमपेक्षितम्? असंयुक्तहलादिः अपेक्षितः। नाम तस्य आरम्भे संयोगः न स्यात्। संयोगो नाम हलोनन्तराः संयोगः इति। पूरयितव्यवाचकत्वं तस्य स्यात्। नाम तद् सः शब्दः कस्यचित् तादृशस्य घटादेः वाचकः स्यात् यस्मिन् घटादौ किमपि पूरयितुं शक्यते, जलं वा अथवा यत्किमपि। तादृशे उत्तरपदे परतः उदकस्य उद इति आदेशः स्यात् इति सूत्रार्थः। एवं किल? एवं तर्हि उदाह्रियते तत्र उदकुम्भः, उदककुम्भः इति तद्रेव अन्यतरस्यां विकल्पः सूत्रे एव उक्तः, तर्हि विकल्पेन भविष्यति इति स्पष्टमेव। एवं किल? अग्रे उदाहरणेषु अविशेषत्वात् तेषां तत्र व्याख्यानं न कृतवान् ग्रन्थकारः, अस्माभिस्तु द्रष्टव्यं। भवतु तर्हि उदकुम्भः उदककुम्भः इत्यत्र उदकस्य कुम्भः इति विग्रहः कर्तव्यः। उदकस्य कुम्भः इत्यत्र उदकन्नाम जलम् इति। उदकस्य कुम्भः इत्यत्र उदकगस् कुम्भसु इत्यवस्थायां षष्ठीसमासः प्रातिपदिकसंज्ञा सुबलुकु उदककुम्भ इति भवति। उदककुम्भ इति शब्दात् उदककुम्भ इति समासावस्थायां तदेव एकहलादौ पूरयितव्येन्यतरस्याम् इत्यनेन सूत्रेण उदकशब्दस्य स्थाने विकल्पेन उद इति आदेशः। अतः अत्र
उदकुम्भः इति सिद्धं। पक्षे यत्र उदक इति आदेशो भवति तत्र उदककुम्भः इति यत्र उद इति आदेशो न भवति तत्र उदककुम्भः इति प्रयोगः सिद्ध्यति इत्यर्थः। एवं किल। एवञ्च अस्य सूत्रस्य उदाहरणं दृष्टम्। अग्रे किं कथयति? एक इति किम्? एवमेव अन्यानि अपि भवितुम् अर्हन्ति रूपाणि। उदचषकः, उदकचषकः, उदद्रोणः, उदकद्रोणः, पूरयितव्यानि एव अपेक्षितानि उत्तरपदानि। अतः तन्मनसि कृत्य भवन्तः अन्यानि अपि रूपाणि अत्र साधयितुं शक्नुवन्ति। अस्तु, प्रत्युदाहरणं प्रस्तूयते। एक इति किम्? एकहलादौ इत्युक्तं खलु, तद् कुतः इति चेत् संयोगादौ परतः उदादेशः यथा न स्यात् तदर्थं। किं प्रत्युदाह्रियते? उदकस्थाली इति प्रत्युदाह्रियते। उदकस्थाली इत्यत्र स्थाली उत्तरपदं पश्यन्तु। उदकस्य स्थाली, उदकस्थाली एवं रीत्या विग्रहः। उत्तरपदं पश्यन्तु, स्थाली। तस्य एकहलादित्वं नास्ति। स थ एतद्व्यञ्जनद्वयम् आदौ वर्तते। अतः तत्र उदकशब्दस्य स्थाने उद इति आदेशो न भवितुम् अर्हति। उदकस्थाली इत्येव तत्र व्यवहर्तव्यम् इति प्रथमं प्रत्युदाहरणं। यदि तु एकहलादौ इति न उच्येत, हलादौ इत्येव उच्येत, तर्हि उदकस्थाली इत्यत्र उत्तरपदस्य हलादित्वं तु अस्ति एव। हलादित्वम् अस्ति इति कृत्वा उदकशब्दस्य स्थाने उद इति आदेशः स्यात्। उदस्थाली इति अनिष्टः प्रयोगः स्यात्, स तु नापेक्षितः। एवं किल। ततः अग्रे पृच्छति, पूरयितव्ये इति किं? नाम पूरयितव्ये इति यदि नोच्येत तर्हि का आपत्तिः? तर्हि अपूरयितव्ये परतः अपि तत्र एकहलादौ अपूरयितव्ये परतः अपि तत्र उदकस्य उदादेशः स्यात्, यस्तु नापेक्षितः। यतः उदकपर्वतः इति। उदकस्य पर्वतः, उदकपर्वतः। नाम उदकस्य पर्वतः नाम जलस्य तु पर्वतः न सम्भवति, न वा? अतः अत्र लाक्षणिकः प्रयोगः एषः ग्राह्यः। उदकस्य नाम उदकस्य पर्वतो नाम तस्मिन् पर्वते जलाधिक्यम् अस्ति इति। तस्मिन् पर्वते वाप्यः अधिकाः वर्तन्ते, कूपाः अधिकाः वर्तन्ते, प्रपाताः सन्ति, नद्यः सन्ति, एवं जलप्राचुर्यं तत्र वर्तते। अतः तत्र एवं रीत्या उच्यते उदकस्य पर्वतः। पर्वते जलं पूरयित्वा नाम पूरयितव्यता तु पर्वतस्य न भवति खलु। यतः केवलं जलमेव तत्र तिष्ठति इति नास्ति खलु, तत्र तु भूभागः अपि अस्ति, अपि च वृक्षाः सन्ति, प्राणिनः सन्ति। एवं रीत्या पूरयितव्यता पर्वतस्य नास्ति इति कृत्वा पर्वतशब्दे परतः उदकशब्दस्य उद इति आदेशो न भवितुम् अर्हति इत्युच्यते। यदि तु पूरयितव्ये इति न पठ्येत सूत्रे, तर्हि तु अपूरयितव्ये पर्वतशब्दे परतः अपि उदकशब्दस्य स्थाने उद इति आदेशः स्यात्। उदपर्वतः इति अनिष्टः प्रयोगः लभ्येत, तन्मा भूत् इति तदर्थं तत्र पूरयितव्ये इत्युच्यते इत्यर्थः। समीचीनम् इति एतावान् विषयः एतत् सूत्रगतः। अधुना वयम् अग्रिमं सूत्रं पश्यामः। अग्रिमं सूत्रं तावत् भवति इत्थम्।
मन्थौदनसक्तुबिन्दुवज्रभारहारवीवधगाहेषु च इति एवं किल। सूत्रे अस्मिन् पदद्वयं भवति। इदं सूत्रम् अपि तदेव अत्रैव अध्याये क्रमशः नाम अष्टाध्याय्याम् अग्रिममेव सूत्रं भवति। कस्मादग्रिमम् इति चेत् तदेव एकहलादौ पूरयितव्येऽन्यतरस्याम् इत्यतः अग्रिमं भवति। किमुच्यते अनेन? आदौ पदच्छेदः द्रष्टव्यः। मन्थौदनसक्तुबिन्दुवज्रभारहारवीवधगाहेषु च गाहेषु इति सप्तम्यन्तं पदमेकं, च इति तु भिन्नं पदम् अव्ययभूतम्। तत्र इतरेतरयोगद्वन्द्वः वर्तते प्रथमे पदे इति। मन्थश्च ओदनश्च सक्तुश्च बिन्दुश्च वज्रश्च भारश्च हारश्च वीवधश्च गाहश्च। मन्थौदनसक्तुबिन्दुवज्रभारहारवीवधः गाहाः तेषु मन्थौदनसक्तुबिन्दुवज्रभारहारवीवधगाहेषु इत्येवं रीत्या तत्र इतरेतरयोगद्वन्द्वः अस्माभिः अवगन्तव्यः। कः सूत्रार्थः इति चेत् सूत्रार्थः स्पष्टः एव। मूले किमपि कथयति वा पश्यन्तु। मन्थौदन उदकस्य उदादेशः वा इति शेषः, परन्तु एषु शब्देषु परतः, केषु मन्थौदन इत्यादिषु एते क्रमशः यदा परतः भवन्ति तदा उदकशब्दस्य स्थाने उद इति आदेशो भवति इत्यर्थः। कुतः सूत्रमारब्धव्यम् इति चेत् कथयति। पूरयितव्यार्थं वचनम् एतद् वचनं क्षन्तव्यः। अपूरयितव्यार्थं वचनं नाम अपूरयितव्यार्थम् इदं वचनं भवति। गतसूत्राय तु पूरयितव्याः एव शब्दाः परतः अपेक्षिताः आसन्, परन्तु एतस्मै सूत्राय तु एतत् सूत्रारम्भस्तु अपूरयितव्यपरतः अपि उदकशब्दस्य उदादेशः भवतु इति एतदर्थं। परन्तु एते एव शब्दाः अपेक्षिताः अपूरयितव्यवाचकाः परतः। गते सूत्रे प्रत्युदाहृताः पर्वत इत्यादयः तु नापेक्षिताः इति केषाञ्चन एव अत्र परिगणनं क्रियते। समीचीनं कथयति। अस्तु, उदाहरणेषु प्रविशामः। प्रथमं शब्दं स्वीकुर्मः। अत्र आहत्य कति शब्दाः सन्ति? मन्थ ओदन सक्तु बिन्दु वज्रभार हार वीवधः गाः 9 शब्दाः वर्तन्ते। क्रमशः एकैकस्य अपि उदाहरणस्य तत्र अर्थपूर्वकं वयं चिन्तनं कुर्वन्तः अग्रे गच्छामः। प्रथमम् उदाहरणं तावत् उदमन्थः उदकमन्थः इत्युच्यते। तत्र उदकेन मन्थः इति। मन्थः नाम मिश्रितः, एतादृशः अर्थः स्वीकर्तुं शक्यते। मथ विलोडने यद्यपि प्रायः धातुः अस्ति अत्र, तथापि नाम उदकेन विलोड्य मिश्रीकृतः कश्चन पदार्थविशेषः, भोज्यपदार्थविशेषो वा अथवा अन्यः पदार्थो वा, तादृशः अर्थः अत्र गृहीतुं शक्यः। अस्तु, तत्र उत्तरपदलोपः आश्रियमाणः वर्तते व्याख्यात्रा। पश्यन्तु, उदकमिश्रः मन्थः इति विग्रहः। मन्थो नाम कः? तद्विषये कथयति। द्रवद्रव्यसम्पृक्ताः सक्तवो मन्थः इति। नाम द्रवद्रव्यं यद् वर्तते, द्रवद्रव्यं किं? जलं वा, तक्रं वा, घृतं वा इति किमपि। घृतेन सक्तूनां भक्षणं तु न श्रूयते। तक्रेण सक्तूनां नाम तक्रे मिश्रीकृत्य अथवा तक्रेण मिश्रीकृत्य सक्तूनां भक्षणं तु प्रसिद्धमेव।
अतः किमुच्यते, द्रवद्रव्यसम्पृक्ताः सक्तवो मन्थः, नाम तेषां मन्थः इति व्यवहारः वर्तते इति। अग्रे कथयति, भर्जितयवपिष्टानि सक्तवः। अर्थं सम्यक्तया कथयन् अस्ति। नाम सक्तवो नाम के इति चेत् भर्जितयवपिष्टानि। अस्माकं तत्र सर्वत्र सक्तु इति व्यवहारः भवति, परन्तु इदानीम् आधुनिके अस्मिन् तत्र परिवेशे सक्तूनां खादनं प्रायः ग्रामेषु एव वर्तते। ग्रामेष्वपि अतिवैरल्येन। तत्र ग्रामेषु तु चणकस्य अपि सक्तवः निर्मीयन्ते, गोधूमस्यापि सक्तवः निर्मीयन्ते, कार्न् एकं भवति, यत् हिन्दीभाषायां मक्की इति उच्यते। संस्कृतेन तस्य नाम न जानामि अहं, द्रष्टव्यं। तस्य सक्तवः प्रसिद्धाः भवन्ति। एवं यवानां सक्तवः अपि प्रसिद्धाः एव सन्ति। अतः अयं किं कथयन् अस्ति, भर्जितयवपिष्टानि, नाम ये यवाः भर्जिताः भ्राष्ट्रे संस्थाप्य अथवा कटाहे, लौहकटाहादिषु संस्थाप्य भर्जनं कृत्वा ततः परं पेषणादिकं कृत्वा निर्मीयन्ते। नाम पेषणं कृत्वा तेषां चूर्णविशेषः निर्मीयते, सः चूर्णविशेषः सक्तवः इत्युच्यते, अथवा सक्तुः इति उच्यते किल। तर्हि तस्य नाम, तेषां नामान्तरं मन्थः इति। परन्तु मन्थः अपि कीदृशः, नाम मन्थः इति नाम तेषां कदा सम्भवति, यदा सम्पृक्तत्वं तेषां भवति। नाम तक्रे संस्थाप्य, तक्रे मिश्रीकृत्य, तक्ररूपी द्रवपदार्थे मिश्रीकृत्य तत्र तेषां मन्थः इति व्यवहारो भवति इति। अतः एव अत्र विग्रहः उच्यमानः अस्ति एतेन, उदकमिश्रः मन्थः, नाम उदकैः मिश्रः अयं मन्थः वर्तते इति। मन्थः नाम सक्तवः अथवा सक्तुः इति। तर्हि अत्र तदेव उत्तरपदलोपसमासः खलु वक्तव्यः। उदकमिश्रः मन्थः इति यदि विग्रहः क्रियते, तर्हि अत्र शाकपार्थिवादिनां सिद्धये उत्तरपदलोपस्योपसङ्ख्यानम् इत्यनेन वार्तिकेन मिश्र इत्यस्य एतावतः भागस्य लोपः उच्यते। अतः उदकमन्थ इति लब्धे। तत्र मन्थौदन इत्यादिना सूत्रेण मन्थशब्दे परतः उदकशब्दस्य स्थाने विकल्पेन उदादेशः, अतः उदमन्थः इति भवति। पक्षे च उदादेशाभावे उदकमन्थः इत्यपि प्रयोगः सिद्ध्यति इत्यर्थः। अस्तु, इति प्रथमम् उदाहरणं। द्वितीयम् उदाहरणं पश्यामः। उदौदनः, उदकौदनः इति उदाहरणद्वयं मूले प्रस्तुतम्। अस्यापि विग्रहः उत्तरपदलोपाश्रयणत्वेन अथवा उत्तरपदलोपपूर्वकः उच्यमानः वर्तते। कथं, व्याख्यातारं पश्यन्तु। उदकमिश्रः इत्यर्थः, नाम उदकमिश्रः ओदनः इति, एवं किल। अथवा उदकेन उदकपक्वः ओदनः इत्यपि भवितुम् अर्हति। उदकेन पक्वः, यद्यपि उदकेनैव पच्यते ओदनः, अतः उदकपक्वः ओदनः अथवा उदकमिश्रः ओदनः इत्यपि अस्माभिः विग्रहः कर्तुं शक्यते। अत्रापि पूर्ववत् उत्तरपदलोपः ज्ञातव्यः। उत्तरपदलोपानन्तरम् उदक ओदन इत्यवस्थायाम् उदकशब्दस्य स्थाने उद इति आदेशो भवति। ततः वृद्धिः उदौदनः, एवं किल, उदौदनः इति रूपं सिद्ध्यति। पक्षे उदादेशाभावात् उदकशब्दे एव सति उदकौदनः इत्यपि प्रयोगो भवति इत्यर्थः, एवं किल। अग्रे मूले उक्तम् इत्यादि, नाम एते अन्येपि इमानि अन्यानि अपि उदाहरणानि अत्र द्रष्टव्यानि। तानि अन्यानि उदाहरणानि क्रमशः व्याख्याता कथयन् अस्ति। कः अस्ति अग्रिमशब्दः सूत्रे इति चेत् सक्तुः। मन्थौदन सक्तु इति शब्दे परतः अपि
तत्र उदकशब्दस्य स्थाने उद इति आदेशो भवति। अत्रापि उत्तरपदलोपः वक्तुं शक्यते खलु। उदकमिश्रः सक्तुः, उदसक्तुः, उदकसक्तुः इति वा। व्याख्यात्र तावत् बहुवचने उच्यमानम् अस्ति। उदसक्तवः, उदकसक्तवः। एकवचने अपि प्रयोगः अस्ति। सक्तुशब्दः तत्र सर्वथा बहुवचनत्वेनैव प्रयोक्तव्यः इति तु न स्यात्। जातौ एकवचनमपि शक्यं खलु वक्तुम्। अस्तु, तर्हि इदमपि सिद्धम्। विग्रहः उक्तः एव अत्र। उदकमिश्रः सक्तुः अथवा उदकेन सक्तुः इत्यपि भवितुम् अर्हति। अस्तु, अग्रे किमस्ति? उदबिन्दवः। उदबिन्दवः नाम शब्दः अग्रिमः वर्तते सूत्रे, बिन्दुः इति। तत्र बहुवचनेन अत्र व्याख्यान् अस्ति। कः नाम उदाहरणं प्रस्तुवन् अस्ति। कः व्याख्याता? उदबिन्दवः, उदकबिन्दवः। अत्र एकवचनेनापि शक्यते, द्विवचनेनापि शक्यते। उदबिन्दुः, उदकबिन्दुः इत्यपि शक्यते। तर्हि कथं विग्रहः इत्येतत्? उदकस्य बिन्दुः इति विग्रहः कर्तुं शक्यते। यत् बिन्दुः तु उदकस्य एव भवति इति नास्ति खलु। अतः उदकस्य बिन्दुः इत्यत्रापि विकल्पेन उदादेशे सति उदबिन्दवः, उदकबिन्दवः इति उदाहरणद्वयम् अस्माभिः ज्ञातव्यम् इत्यर्थः। एवं किल। अग्रिमः शब्दः कः वर्तते सूत्रे? वज्र इति। तस्य उदाहरणं ददाति। उदवज्रः, उदकवज्रः नाम कस्य कृते उच्यते? उदवज्रः इति व्यवहारः चेत् तत्र कदाचित् आकाशात् जलस्य हिमखण्डाः पतन्ति। एकस्तु भवति हिमपातः, सः न। हिमपाते तु वज्रत्वं न भवति। वज्रत्वं नाम कठोरत्वं न भवति। कदाचित् वृष्टिकाले वयं पश्यामः हिमखण्डाः, किञ्चित् ईषत् स्थूलाः हिमखण्डाः उपृष्टात् पतन्ति। शिरसि पतन्ति चेत् व्रणः एव भवति, अथवा तत्र सस्येषु पतति चेत् सस्यानां नाशं करोति। अतः तद् अत्र नाम हिमखण्डविशेषाः उदवज्र इति शब्देन विवक्षिताः। भाषान्तरे हिन्द्यां तत्र ओला इति अपि कथयन्ति, अथवा उपलवृष्टिः इत्यपि व्यवहारः तस्य क्रियते। अतः तदर्थम् अत्र तत्र उदवज्रः, उदकवज्रः नाम तदर्थं तस्य यः अर्थः सः अर्थः अत्र ग्राह्यः। अन्यथा नाम कुतः नाम तत्र मूलप्रकृतिः तु तत्र जलम् एव अस्ति किल। जलं तत्र तादृशपरिवेशे क्वचित् स्थितं यत्र तस्य हिमत्वेन परिवर्तनं जातम्। अतः हिमत्वेन परिवर्तने सति नाम तत्र आकाशे एव सा प्रक्रिया भवति। आकाशे एव क्वचित् मेघमण्डले एव तथा तत्र आटोमेटिक् रेफ्रिजिरेटर् किमपि स्यात् वा अर्थात् प्रकृतेः तादृशी व्यवस्था। तस्यां प्रकृतौ ते जलखण्डाः हिमत्वं प्राप्नुवन्ति। हिमत्वप्रापणात् परं भूमौ आगत्य पतन्ति। अतः तेषाम् उदवज्रः इति नाम अतः एव ते उदकस्य वज्राः जायन्ते। वज्राः नाम कठोरत्वं, घनत्वं तेषु तिष्ठति इत्यर्थः। अतः एतादृशवज्रशब्दे परतः अपि उदकशब्दस्य उद इति आदेशः विकल्पेन कर्तव्यः। उदादेशपक्षे उदवज्रः इति प्रयोगः, उदादेशाभावपक्षे उदकवज्रः इति प्रयोगो भवति इत्यर्थः। एवं किल। ततः परम् अग्रिमं शब्दं वयं पश्यामः सूत्रे। भार इति शब्दः अस्ति। उदकस्य भारः, उदकभारः। भारशब्दस्य च अर्थः अस्माभिः ज्ञायते एव। तर्हि
अत्रापि उदकशब्दस्य विकल्पेन उदादेशे सति उदभारः उदकभारः इति रूपद्वयं लभ्यते। अग्रिमः शब्दः वर्तते उदहारः उदकहारः, नाम सूत्रे शब्दः वर्तते हार इति शब्दः, एवं किल। तर्हि तत्र उदकं हरति इति उदहारः इत्यपि भवितुम् अर्हति। यथा कुम्भं करोति इति कुम्भकारः उपपदसमासाश्रयणम् अत्र कर्तुं शक्यते। उदकं हरति इति उदकहारः अथवा उदहारः इति प्रयोगद्वयं भवति। उदकं हरति इति विग्रहे हृण्यहरणे इति धातोः कर्मण्यण् इत्यस्मात् सूत्रात् अण् प्रत्ययः। अन्या सर्वापि प्रक्रिया कुम्भकार इति तत्पुरुषे पठिता या प्रक्रिया तद्वदेव कुम्भकारः इति प्रयोगस्य साधनसमये तद् भवन्तः जानन्ति एव। अतः अत्र अणिपरतः नाम हार इति शब्दे परतः उदकशब्दस्य स्थाने विकल्पेन उदादेशः, अतः उदहारः उदकहारः इति प्रयोगद्वयं भवति सिद्धम् इत्यर्थः। समीचीनम्। ततः अग्रिमः शब्दः दृश्यते तत्र हार एतदनन्तरं वर्तते वीवध इति सूत्रे। तत्र तस्मिन् शब्दे परतः अपि प्रयोगद्वयं लभ्यते, उदवीवधः उदकवीवधः इति। तर्हि तत्र विग्रहः कथम् उदकस्य वीवधः इत्यवस्थायां तदेव समासादिकं कृत्वा ततः सर्वान्ते उदकशब्दस्य स्थाने उदादेशः, अतः उदवीवधः इत्यपि भवति उदकवीवधः इत्यपि भवति। अग्रिमः शब्दः तत्र वीवध इति शब्दस्य अर्थं व्याख्यायां कथयन् अस्ति। ततः पूर्वं तत्र गाः शब्दस्य उदाहरणं कथयति। अस्तु, वयं गाः शब्दस्य उदाहरणं पश्चात् कथयिष्यामः। आदौ वीवध इति शब्दस्य व्याख्यानं यत् कृतवान् व्याख्याता तद्दृष्ट्वा गच्छामः। किं कथयति पश्यन्तु। वीवधस्तु जलाद्याहरणयोग्यः उभयतः शिक्यः स्कन्धबाह्यः काष्ठविशेषः इति। नाम तत्र कदाचित् भवद्भिः ग्रामेषु दृष्टं स्याद् वा, कूपात् जनाः यदा जलम् आनयन्ति पात्रविशेषे पूरयित्वा, तदा ते कथं पात्रद्वयम् उन्नयन्ति इति चेत् तत्र आदौ ते एकं दण्डं स्वीकुर्वन्ति। दण्डे तत्र लौहस्य तन्त्रीद्वयं योजयन्ति, दण्डस्य भागद्वये अपि। तस्यां तन्त्र्यां, लौहतन्त्र्यां वा अथवा सूत्रतन्त्रिः वा, तस्यां तन्त्र्यां पात्रद्वयं योजयन्ति अधः। तत्पूरयित्वा तत्स्कन्धञ्च तद्दण्डञ्च स्कन्धे संस्थाप्य जलाहरणं कुर्वन्ति, जलस्य आनयनं कुर्वन्ति इति अधुनापि दृश्यते। अद्यत्वेपि सः अयं विषयः दृश्यते। अतः तत्र कथयति वीवधस्तु जलाद्याहरणयोग्यः उभयतः, नाम जलादीनां पदार्थानाम् आहरणयोग्यः उभयतः शिक्यः। शिक्यः नाम तदेव यस्य स्कन्धभागात् दण्डे संस्थाप्य अधः तत्र आलम्बनं कृतं भवति इति। स्कन्धबाह्यः काष्ठविशेषः इति कथयति। स्कन्धबाह्यः नाम स्कन्धस्य बहिर्भागे तत्र स्थापितः अथवा स्कन्धस्य उपरि विद्यमाने स्थापितः कश्चन काष्ठविशेषः अत्र उच्यते एतेन निर्मितेन शब्देन। केन? वीवध, नाम वीवध इत्यस्य अर्थः एतावता उक्तः। नाम तादृशः पात्रविशेषः इति। शिक्यम् इत्यस्य अर्थः उच्यते तत्र कोशकारेण द्रव्यरक्षार्थरज्जुमयाधारविशेषः इति उच्यते। हस्तग्राह्ये रचयति विधिं पीठक उलूखलाद्यैः छिद्रं
ह्यन्तर्निहितवयुनः शिक्यभाण्डेषु तद्वित् इति क्वचित् तत्र भागवतस्य उदाहरणं दर्शयति। शिक्या शिका इति नामान्तराणि अपि वर्तन्ते। नाम तदेव हिन्द्याम् अस्य व्यवहारः भवति बहङ्गी इति, बहङ्गी इत्युच्यते। अतः तत् सः वस्तुविशेषः इत्येव कथनीयम्। अतः सः अर्थः भवति विवध इत्यस्य। वस्तुविशेषः अपि कीदृशः? जलाद्याहरणनिमित्तं प्रयुज्यमानः स्कन्धे स्थापितेन दण्डेन सह संलग्नश्च इति अत्र आहत्य अर्थः अवगन्तव्यः। अतः तस्मिन् जलादीनामपि आहरणं भवति इति कृत्वा उदकस्य तत्र विवधः इति विग्रहे सति समासादिकं सुब्लुक् इत्यादिकं सर्वं कृत्वा उदकविवध इत्यवस्थायां विकल्पेन उदादेशः। अतः उदविवधः इत्यपि उदाहरणं भवति, उदकविवधः इत्यपि उदाहरणं भवति इत्यर्थः। एवं किल। अग्रिमः शब्दः वर्तते, अन्तिमः शब्दः सूत्रे गाः इति शब्दः। सः पूर्वं व्याख्यातः। विवधशब्दस्य व्याख्यानात् पूर्वं तस्य उदाहरणद्वयं दत्तं व्याख्यात्रा। उचितं तु भवति स्म विवधशब्दस्य आदौ एव व्याख्यानं कृत्वा सर्वान्ते उदकगाः इति, नाम गाः-शब्दे परतः उदाहरणं यद्भवति तत् सर्वान्ते वदेत्। अस्तु, व्याख्याता स्वतन्त्रः स्वव्याख्यारचने। अस्तु, तर्हि उदकङ्गाहते उदगाहः इति, अथवा उदकस्य गाहः उदकगाहः इति। तत्र गाहः इत्यस्य स्नानम् इत्यपि अर्थः भवति। अतः उदकङ्गाहते इति यदि वक्तव्यं तर्हि तत्र तदेव उपपदसमासः वक्तव्यः स्यात् इति। यथा अस्माभिः तदेव उदकं हरति उदहारः इति निर्मितं तद्वत् गाः इत्यत्र गाहृविलोडने इति धातुः भवति प्रायः इति भावयामि। अतः प्रकृते गाहृ अवगाहे वा इति द्रष्टव्यम् एकवारं। गाहू विलोडने इति ऊदितधातुः कश्चन भवति। अस्तु, गाहते इत्यादीनि रूपाणि भवन्ति। गाहते इति गाहः इत्यपि भवितुम् अर्हति। तत्र पचादित्वात् अचं कृत्वा उदकस्य गाहः अथवा उदके गाहः एवं रीत्या विग्रहः भवितुम् अर्हति। अथवा उदकं गाहते नाम विलोडयति इत्यर्थः इत्यपि तत्र अर्थः भवितुम् अर्हति। अथवा उदके एव यः सर्वदा आत्मनः विलोडनं करोति तादृशः, नाम उदके एव निमग्नः यः वर्तते सोऽपि अत्र उदकगाः, नाम बहुविधरीत्या अत्र विग्रहः अस्माभिः प्रसङ्गानुसारम् उचितः विग्रहः अत्र दर्शयितुं शक्यते। सर्वविधे अपि विग्रहे उदकगाः इत्यवस्थायां लब्धायाम् उदकशब्दस्य स्थाने विकल्पेन उदादेशः। अतः उदगाहः इत्यपि प्रयोगः, उदादेशाभावे उदकगाहः इत्यपि प्रयोगो भवति इत्यर्थः। इति एतावान् विशेषः एतत् सूत्रगतः भवति। समीचीनम्। एवञ्च अग्रिमं सूत्रं वयम् इदानीं प्रविशामः। अग्रिमं सूत्रं भवति तत्र एवम्: इको ह्रस्वोऽज्ञो गालवस्य इति। एतेन सूत्रेण अस्य सूत्रस्य पदच्छेदः आदौ द्रष्टव्यः। किं कथयति? इकः इति एकं पदं षष्ठीविभक्तेः एकवचनान्तं तद्भवति। इक् इति मूलशब्दः तत्र। ह्रस्वः इति प्रथमान्तं भवति, प्रथमाविभक्तेः एकवचनम्। अङ्न्यः, अग्रिमं पदं किम्? अङ्न्यः। तत्र षष्ठीविभक्तेः एकवचनम् अस्ति। ततः गालवस्य
इत्यत्रापि षष्ठीविभक्तेः एकवचनं वर्तते। एवं किल। गालवः कश्चन पाणिनेः प्राक्तनः आचार्यः, अतः तस्य अत्र स्मरणं कृतवान् अस्ति। अस्तु, तर्हि अनुवर्तनं कस्य? अन्यतरस्याम् इत्यस्य अनुवर्तनं भवति। कुतः? गतसूत्रं यत् पठितं, गतसूत्रं किं पठितं? गतादपि गतसूत्रम् एकहलादौ पूरयितव्येऽन्यतरस्याम् इति, तस्मात् सूत्रात् अन्यतरस्याम् इति अत्रापि अनुवर्तते। उत्तरपदे इति अधिकारस्तु वर्तते एव। किं कथयति व्याख्याता? अङ्यः इति छेदः। अङ्यः इत्यत्र समासः अस्ति खलु, न ङी अङी इति, न ङी अङी इति। ङी इत्यनेन किं ग्राह्यं? ङीप् ङीष् ङीन् एतेषु यः कोऽपि। अतः न ङी अङी तस्याः, नैव तस्य, यथा ङी इति तु प्रत्ययः वर्तते, अतः तस्य सः तु पुल्लिङ्गे व्यवहर्तुं शक्यः। एवं वा? न, स्त्रीलिङ्गे अपि व्यवहृतः दृश्यते किल, परन्तु पुल्लिङ्गे अपि व्यवहृतश्चेदपि तत्र वातप्रमी इत्यस्य यथा वातप्रम्यः इति प्रयोगः भवति, तद्वदस्यापि अङ्यः इति प्रयोगः पुल्लिङ्गे अपि भवितुम् अर्हत्येव किल, नास्ति क्लेशः। यदि स्त्रियां व्यवहृतः तर्हि अपि अङ्यः इति प्रयोगः भवितुमेव अर्हति इति कृत्वा उभयथापि क्लेशो नास्ति। अस्तु, भवतु नाम, नायं विषयः अत्रत्यः मुख्यः, तथापि अस्माभिः तु ज्ञातव्यः। अस्तु, तर्हि न ङी अङी तस्य अङ्यः इति, अथवा तस्याः अङ्याः इति। सत्यं, स्त्रीलिङ्गे चेत् अङ्याः इति भवेत् किल, भवती भवत्याः इति, अङ्गी अङ्याः इति। अपरे टीकाकाराः कथं व्याख्यातवन्तः अथवा विगृहीतवन्तः तत् पश्यामो वा? एवमेव विगृहीतमस्ति। न ङी अङी तस्य अङ्यः नाम पुल्लिङ्गे एव स्वीकृतः वर्तते अयं शब्दः। अस्तु, तर्हि अङी इति पुल्लिङ्गे विद्यमानस्य षष्ठीविभक्तेः एकवचनं भवति अङ्यः इति। अनुवर्तनं सर्वं चिन्तितम्, अधिकारः दृष्टः। इदानीं सूत्रार्थः कर्तव्यः। सूत्रार्थः मूले उच्यमानः अस्ति ग्रन्थकारेण। किं कथयति पश्यन्तु। इगन्तस्य, इक् इक् इति अस्ति खलु उपरि, इकः इत्युक्तं किल। इगन्तस्य, इक् तु प्रत्ययः नास्ति किल, अतः प्रत्ययग्रहणे यस्मात् सः गृहीतः, नाम प्रत्ययग्रहणे यस्मात् सः विहितः तदादेस्तदन्तस्य ग्रहणम् इति यत् पूर्वं पठितम् इति उत्तरपदाधिकारे न प्रवर्तते। हृदयस्य हृल्लेखदण्डासेषु इति सूत्रे लेखग्रहणसामर्थ्यात् इति यदुक्तं तदत्र मा शङ्कन्ताम्, तस्य शङ्का अत्र न कर्तव्या। कुतः? यतः इक् इति प्रत्ययः नास्ति, इक् इति प्रत्याहारः गृहीतः, तत्र तु तदन्तविधिः भवत्येव। अतः इगन्तस्य अङ्यन्तस्य, अतः इगन्तस्य इति अर्थः लभ्यते इत्यर्थः। एवमेव अङ्यन्तस्य इत्यत्रापि तदन्तविधिः, परन्तु अङ्यन्तस्य इति उच्यते किल, अङ्यन्तस्य नाम अङ्यन्तस्य इति उच्यते सति ङी इति प्रत्ययः वर्तते खलु, इक् इति प्रत्ययः नास्ति इति अङ्गीकुर्मः। ङी तु प्रत्ययः एव किल, तस्य स्थाने तत्र तदन्तस्य ग्रहणं कुतः? परन्तु सत्यं तद्विषये क्लेशो नास्ति। उत्तरपदाधिकारे अपि उत्तरपदेन यस्य सम्बन्धः वर्तते अथवा उत्तरपदत्वेन यस्य एकवाक्यता उपतिष्ठते तस्य एव अङ्यन्तत्वम् इति। तत्रैव तत्र प्रत्ययग्रहणे तदन्ताः ग्राह्याः इति निषेधः। नाम प्रत्ययग्रहणं नाम प्रत्ययः यत्र परतः
लभ्यमानः वर्तते। यथा घरूप इत्यादिषु दृष्टम् अस्माभिः ब्राह्मणितरा इति। तत्र तर इति प्रत्ययः परतः नाम तस्मात् परतः तस्मात् परतः तस्मिन् परतः सति प्राक्तनस्य ह्रस्वः खलु उच्यते। परन्तु अत्र तु अङ्यन्तता कस्य अपेक्षिता? उत्तरपदस्य नापेक्षिता, पूर्वपदस्य अपेक्षिता। अतः तत्र उत्तरपदे इति परतः नाम उत्तरपदे इति अधिकारे सति नाम सः विचारः नाम क्षन्तव्यः नाम सः विचारः कः? प्रत्ययग्रहणे तदन्ताः ग्राह्याः इति विचारः तत्रैव सम्भवति यत्र उत्तरत्वेन तत्र प्रत्ययस्य उपस्थितिः भवति। नाम यथा ब्राह्मणीतरा इत्यत्र ब्राह्मणी इति पूर्वपदं तत्र ततः तर इति तरप् इति प्रत्ययः विधीयते। तत्र संशयः यदा जायते अत्र तरबन्तङ्ग्राह्यं वा तरपग्राह्यो वा इति चेत् तत्र नियमः क्रियते। नाम भोः उत्तरपदाधिकारे तत्र तदन्तस्य ग्रहणं न भवति। परन्तु अत्र अङ्यन्तस्य इति यः निषेधः उच्यमानः वर्तते सः निषेधस्तु नाम इदम् अङ्यन्तम् अत्र पूर्वपदत्वेन नोच्यमानं वर्तते। क्षन्तव्यः उत्तरपदत्वेन नोच्यमानं वर्तते, पूर्वपदत्वेन उच्यमानं वर्तते। पूर्वपदत्वे सति तस्य ग्रहणे तत्र क्लेशः एव नास्ति। यतः तत् सूत्रार्थं दृष्ट्वा भवतां स्पष्टता भविष्यति। सूत्रार्थं पश्यन्तु। इगन्तस्य अङ्यन्तस्य ह्रस्वः वा स्यात् उत्तरपदे परतः। अपि च एतद् उत्तरपदत्वेन ङन्तस्य अथवा ङी इत्यस्य उत्तरत्वेन ग्रहणं कुतः न शक्यते? यथा अङ्यः इति षष्ठी अस्ति, सप्तमी यदि अभविष्यत् तर्हि तादृशः विचारः अत्र भवितुम् अर्हति स्म। प्रत्ययग्रहणे तदन्ताः ग्राह्याः इति न्यायस्य निषेधविचारः अथवा अप्रवृत्तिविचारः अत्र भवितुम् अर्हति स्म। अतः न भवतां तु एषा स्पष्टता एषा शङ्का बुद्धौ न जायेत, मम बुद्धौ जाता, अतः तस्याः चर्चा किञ्चित् भवद्भिः सह अत्र कृता। नाम ङी इति प्रत्ययः खलु, अतः कथम् अत्र तदन्तः गृह्यते इति चेत् सत्यं प्रत्ययः, परन्तु अस्य स्थितिः क्व अस्ति इति अवलोकनीयं खलु। उत्तरपदत्वेन अस्य स्थितिर्नास्ति, अस्य तु पूर्वपदत्वेन परिगणनम् अस्ति। यदि उत्तरपदत्वेन वा अथवा पूर्वपदात् परतः वा अत्र ङी इति उक्तः अभविष्यत् तदा प्रत्ययग्रहणे तदन्ताः ग्राह्याः इति निषेधः अस्माभिः वक्तुं शक्यते स्म। परन्तु न तथा। एतादृशी एव स्थितिः समानरूपेण तत्रापि अस्ति। क्व घरूप इत्यत्र पश्यन्तु, तत्र सूत्रार्थः कृतः भाजपुंसकाद् यः ङी तदन्तस्य अनेकाचः इत्युक्तं। तत्र अनेकाचः इत्यपि कारणं भवति, परन्तु ङी इति तत्र उत्तरत्वेन न परिगण्यते, तत्तु पूर्वपदस्य विषये उच्यते। अतः पूर्वपदस्य तदन्तग्रहणे तु नास्ति क्लेशः इति। भवतु, मम मनसि एव काचित् जिज्ञासा उत्पन्ना, मया तस्याः परिहारार्थं किञ्चिदत्र चर्चितं। भवतां तु एषः विषयः स्पष्टः स्यात् इति भावयामि। यदि भवतामपि एषा जिज्ञासा जाता स्यात् तर्हि एवं रीत्या परिहारम् अवगच्छन्तु इति मम अत्र प्रयत्नः। अस्तु, इतोपि अधिका स्पष्टता तु उदाहरणे भविष्यति। व्याख्याता किमपि कथयति वा न कथयति? अस्तु, साक्षात् उदाहरणचर्चा क्रियते, मूले अपि व्याख्यात्रापि। किमुदाहरणं? ग्रामणीपुत्रः इति कथयति व्याख्याता। कथयति षष्ठी कर्मधारयः षष्ठीसमासो वा इति कथयति। नाम अत्र कर्मधारयः समासः अपि वक्तुं शक्यते, अथवा षष्ठीसमासोऽपि अत्र वक्तुं शक्यते। एवं किल? अतः कथमत्र षष्ठीसमासः स्वीकर्तव्यः? यदि कथमत्र विग्रहः? तर्हि तु अत्र विग्रहः ज्ञातव्यः। ग्रामण्याः पुत्रः, ग्रामणीपुत्रः।
ग्रामण्याः पुत्रः इति विग्रहः उच्यते वा अथवा ग्रामण्यः इति विग्रहः वक्तव्यः वा? तत्र ग्रामणी वातप्रमी अनयोः रूपाणि समानरूपेणैव प्रवर्तन्ते किल। अतः ग्रामणी इत्यस्य षष्ठीविभक्तेः एकवचनं किं भवति? आम्, ग्रामण्यः इत्येव प्रयोगः भवति, ग्रामण्याः इति न भवति। भवन्तः पश्यन्तु, सूत्रकारेणापि पुल्लिङ्गे विद्यमानस्य ईकारान्तस्य कथं तत्र षष्ठ्यन्तं प्रयुक्तम् अन्यः। एवमेव ग्रामणी इति यः शब्दः अस्माभिः शब्दाधिकारे पठितः तस्य दीर्घ ईकारान्तस्यापि तत्र ग्रामण्यः इति षष्ठीविभक्तेः एकवचने प्रयोगः भवति। एवं खलु? अयं शब्दः शब्दाधिकारे अस्माभिः सम्यक्तया साधितः वर्तते। अतः कथमत्र विग्रहः? ग्रामण्यः पुत्रः, ग्रामणीपुत्रः, ग्रामणिपुत्रः। अस्तु, ग्रामण्यः विग्रहः इत्यवस्थायां ततः ग्रामणी ङस् पुत्रसु इति तत्र यदि तु कर्मधारयः, यतः पश्यतु उभयविधरीत्यापि समासः चिन्तनीयः। तत्र कर्मधारयः षष्ठीसमासो वा, कर्मधारयः यदि कर्तव्यः तदा विग्रहः कथं? ग्रामणीश्चासौ पुत्रश्च, नाम अयं पुत्रः ग्रामणीः अस्ति, ग्रामं नयति इति ग्रामणीः इति अस्माभिः पूर्वं साधितम् अस्ति। एवं किल? षष्ठीसमासो वा, षष्ठीसमासः यत्र तत्र तु विग्रहः ग्रामण्यः पुत्रः, उभयविधायामपि अवस्थायां तत्र ग्रामणीपुत्रः इति ग्रामणीपुत्र इति स्थितिः लभ्यते। तत्र इको ह्रस्वो ङो गालवस्य इत्यनेन सूत्रेण ग्रामणी इत्यत्र अङ्यन्तस्य, ग्रामणी इत्यस्य अन्ते विद्यमानस्य ईकारस्य स्थाने विकल्पेन ह्रस्वः भवति इति। एवं खलु? अतः ह्रस्वपक्षे ग्रामणीपुत्रः इति प्रयोगः, ह्रस्वाभावपक्षे तु ग्रामणीपुत्रः इति भवति इत्यर्थः। एवं किल? अग्रे कथयति, किं कथयति व्याख्याता? नीधातोः ईकारोऽयम् इति। नाम ग्रामणी इत्यत्र यः ईकारः वर्तते सः ईकारः नी इति धातोः वर्तते, न तु ङी प्रत्ययः इति भावः। अयं ङी प्रत्ययः नास्ति, ङी प्रत्ययस्तत्र न शङ्कनीयः, अत एव ह्रस्वः प्रवर्तते न वा? यतः अन्यः इत्युक्तं, ङन्तता यदि स्यात् तर्हि तु ह्रस्वः न स्यात् इति। समीचीनम्। अग्रे किं कथयति? मूले पश्यन्तु, प्रत्युदाहरणं प्रस्तौति। किम्? इकः किं रमापतिः इत्युच्यते खलु। नाम तत्र अङ्यन्तमपि कीदृशम् अपेक्षितम्? इगन्तम् अपेक्षितं। तत्र इकः वर्तते, ईकारः वर्तते खलु। ग्रामणी इत्यत्र णकारात् परः ईकारः वर्तते, तस्य च इक् प्रत्याहारे अन्तर्भावः भवति अणुदितसूत्रद्वारा तस्य दीर्घस्यापि ग्रहणात्। तत्र दीर्घः ईकारः तत्र इकि अन्तर्भवति इति कृत्वा इकः एव ह्रस्वः इति। तेन रमापतिः इत्यत्र तु इक् प्रत्याहारे अनन्तर्भूतस्य आकारस्य ह्रस्वस्तु न भवति इति। रमायाः पतिः रमापतिः इत्यत्र पतिशब्दे परतः, नाम उत्तरपदं किम् अस्ति? पतिः इति वर्तते, तस्मिन् परतः रमा इत्यस्य ह्रस्वस्तु न भवति इति। कुतः? अङ्यन्तम् अस्ति, अङ्गीकुर्मः, परन्तु इगन्तं नास्ति। तस्य अन्ते तु आ इति अस्ति, रमा इति। स च आकारः इक् प्रत्याहारे नान्तर्भवति, अतः रमापतिः इत्येव वक्तव्यं। ह्रस्वं विधाय रमपतिः इति अनिष्टः प्रयोगस्तु न व्यवहर्तव्यः। आम्, रमते इति रमः, तस्य रमस्य पतिः नाम स्वामी रमपतिः इति तु प्रकारान्तरेण रूपसिद्धिः कर्तव्या भवति। नाम तथापि सिद्ध्येत्, परन्तु रमाशब्दमादाय रमपतिः इति न भवति इति स्पष्टतया बुद्धौ स्थापनीयम्। अग्रे प्रत्युदाहरति, अन्यः इति किं? गौरीपतिः इति।
गौर्याः पतिः गौरीपतिः इति। तत्र पति इति उत्तरपदं परतः वर्तते अस्ति, अङ्गीकुर्मः। परन्तु पूर्वपदं यद् वर्तते तद् इगन्तमपि अस्ति, सत्यं, तदपि अङ्गीकुर्मः। यथा ईकारः अन्ते अस्ति, स च इक् इति प्रत्याहारे अन्तर्भवति, परन्तु ण्यन्तत्वं तस्य वर्तते, अङ्यन्तत्वं नास्ति। अस्माकं कृते अङ्यन्तत्वम् अपेक्षितं। कुतः ण्यन्तत्वं वर्तते इति चेत् षिद्गौरादिभ्यश्च इत्यनेन सूत्रेण तत्र ङीष् विहितो वर्तते, अतः तत्र ण्यन्तत्वात् ह्रस्वो न भवति। अतः गौरीपतिः इति न भवति, गौरीपतिः इत्येव भवति इति प्रत्युदाहरणस्य स्वारस्यं। गौरीपतिः इत्यत्रापि ह्रस्वः यथा न स्यात् तदर्थं तत्र आङ्यः इति पदनिवेशसूत्रे कृतः इत्यर्थः। एवं किल। ततः अग्रे किम् अस्ति? व्याख्याता इतः अग्रे किञ्चित् कथयन् अस्ति। ननु गालवग्रहणस्य विकल्पार्थकत्वं किन्न स्यात्? गालवाचार्यस्य तत्र ग्रहणेनैव विकल्पः सिद्ध्यति खलु, न वा? किन्न स्यात् इत्य आह किमाह अन्यतरस्याम् इत्यनुवृत्तेरिति मूले उक्तं। किमुक्तं? गालवग्रहणं पूजार्थं कुतः अन्यतरस्याम् इत्यनुवृत्तेः। नाम गालव अन्यतरस्याम् इत्यनेन एव कुतः एकहलादौ पूरयितव्यन्यतरस्याम् इत्यस्मात् सूत्रात् अन्यतरस्याम् इति अनुवृत्तिद्वारैव विकल्पः सिद्धः खलु। ग्रामणीपुत्रः ग्रामणीपुत्रः इति प्रयोगद्वयमपि सिद्धं खलु। अतः गालवग्रहणं कुतः इति चेत् तत्र कथयति पूजार्थं। पाणिनेः प्राक्तन आचार्यः गालवः, तस्य पूजार्थं नाम सम्माननार्थम् इत्यर्थः। नाम आचार्यः गालवः अपि एतां व्यवस्थां स्वकीये शब्दानुशासने कथयति। अतः मयापि इदम् उच्यमानं वर्तते, मयापि अत्र विकल्पत्वेन इदम् उच्यमानम् अस्ति। अतः सादरं मत्प्राक्तनस्य आचार्यस्य अत्र स्मरणं तस्य कृते तस्य पूजार्थं नाम सम्माननं, तस्य सम्माननार्थम् अत्र मया क्रियते इति पाणिनेः आशयः। यद्यपि पाणिनिः जानाति यत् अन्यतरस्याम् इति अनुवर्तनादपि विकल्पः शक्यः साधयितुं, परन्तु एवं रीत्या एतादृशस्थलेषु अस्माभिः अवगन्तव्यं। किञ्च नायं विषयः अस्माकं कृते नूतनः। एतादृशपूजार्थं प्राणिनेः प्राक्तनानां वैयाकरणानाम् अथवा शब्दानुशासनकृताम् अथवा पाणिनेः प्राक्तनानां ऋषीणां स्मरणं पाणिनिना बहुत्र पूजार्थं कृतं वर्तते, पठितञ्च अस्माभिः। अस्तु, तादृशेषु एव एकं स्थलम् इदमपि इति भावः। एवं किल। अस्तु, अग्रे कः विषयः तद्द्रष्टव्यम्। अग्रे अस्ति वार्तिकमेकं, तस्य आरम्भं मध्ये पदच्छेदादिकं पश्यामः। कदाचित् उदाहरणचर्चा तु अत्र अग्रिमपाठे करिष्यते, अथवा यत्किञ्चित् पश्यामः अधुना अवशिष्टे निमेषद्वये। वार्तिकम् अस्ति, किमस्ति? इयं वङ् भाविनामव्ययानाञ्चनेति वाच्यम् इत्यस्ति किल। वार्तिकस्य पदच्छेदो द्रष्टव्यः। इयं वङ् भाविनाम् इति प्रथमं पदं षष्ठीविभक्तेः बहुवचनान्तम्। इयं वङ् भाविन् इति नकारान्तस्य षष्ठीविभक्तेः बहुवचनम् इदं भवति। अव्ययानाम् इत्यपि षष्ठीविभक्तेः बहुवचनं भवति। अव्ययानाम् इति विशेष्यस्य इयं वङ् भाविनाम् इति पदं विशेषणं भवति। नाम अव्ययानां, कीदृशानाम् अव्ययानाम् इति चेत् इयं वङ् भाविनाम् अव्ययानाम् इत्यर्थः। अग्रे
च इति पदं वर्तते तत्तु अव्ययपदं नेति वाच्यं न इति अव्ययम् इति इत्यपि अव्ययं वाच्यमिति प्रथमान्तम् इति पदच्छेदः केवलः अस्माभिः अस्य वार्तिकस्य अद्य दृष्टः एतस्य अर्थः उदाहरणानि तु अग्रिमे पाठे अस्माभिः चर्चयिष्यन्ते अद्यतनपाठः अत्रैव उपसंह्रियते एवञ्च सप्तमः एषः पाठः समासाश्रयविधिप्रकरणस्य सम्पन्नतां याति मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते सर्वेभ्यः श्रोतृभ्यः नमः